विष्णु पुराणम षष्ठांशः सप्तमोऽध्यायः ब्रह्मयोग निर्णयः। केशिध्वज उवाच, न प्रार्थितं त्वया कस्मात् अस्माद् राज्यम् अखण्टकम्। राज्यलाभात् विना नान्यत् क्षत्रियाणामतिप्रियम्। खांडिक्य उवाच, केशिध्वज निबोधत्वं मया न प्रार्थितं यतः राज्यम् एतत् अशेषं ते यत्र गृह्णन्त्य पंडिताः। क्षत्रियाणाम् अयं धर्मो यत् प्रजापरिपालनम्। वदश्च धर्मयुद्धेन स्वराज्यपरिपन्थिनाम्। तत्राशक्तस्य मे दोषो नैवास्त्यपहृते त्वया। बन्धायैव भवत्येषा ह्यविद्याप्यक्रमोज्जिता। अल्पोपभोगलिप्सार्थम् इयं राज्यस्पृहा मम। अन्येषां दोषजस्यैव धर्मं वै नानुरुध्यते। नैयाज्ञा क्षत्रबन्धूनां धर्म एतत् सथा मतम्। अतो न याचितं राज्यम् अविद्यान्तर्गतं तव। राज्ये गृह्णन्त्य विद्वांसो ममत्वाहृतचेतसः। अहं मान महापान मदमत्तान मादृशाः। श्रीपराशर उवाच, प्रहृष्ट साध्विति ततः प्राह केशिध्वजो नृपः। खाण्डिक्यजनकं प्रीत्या श्रूयतां वचनं मम। केशिध्वज उवाच, अहं ह्यविद्यया कृत्युं तर्तुकामः करोमि वै। राज्यं यागांश्च विविधान् योगैः पुण्यक्षयं तथा। तदिदं ते मनोदिष्ट्या विवेकैश्वर्यतां गतं। तच्छ्रूयताम् अविद्यया स्वरूपं कुलनन्दन। अनात्मन्यात्मबुद्धिर्या चास्मे स्वमिति या मतिः। संसारतरो सम्भूते बीजमेतद्विधा स्थितम्। पञ्चभूतात्मके देहे देहि मोहतमोवृतः। अहं ममैतद् इत्युच्चैः कुरोते कुमतिर्मतिम्। आकाशवायुवग्निजल पृथिवीभ्य पृथक् स्थिते। आत्मन्यात्मम् अयं भावं करोति कलेवरे। कलेवरोपभोग्यं हि गृहक्षेत्रादिकं चकः। अदेहे ह्यात्मनि प्राज्ञे ममेदम् इति मन्यते। इत्थं च पुत्रपौत्रेषु तद्देहोत्पादितेषु कः करोति पण्डितस्वाम्यम् अनात्मनि कलेवरे। सर्वं देहोपभोगाय कुरोते कर्म मानवः। देहश्चान्यो यदा पुंसस्तदा बन्धाय तत्परम्। मृण्मयं हि यथा गेहं लिप्यते वै मृदं भसा। पार्थिवोऽयं तथा देहो मृदं
वालेपनस्थितः पञ्चभूतात्मकैर्भोगोः पञ्चभूतात्मकं वपुः आप्यायते यदि ततः पुंसो भोगोत्र किं कृतः अनेक जन्म सहस्रीं संसार पदवीं व्रजन् मोहश्रमं प्रयातोऽसौ वासनरे मुकुटिन्तः मोहश्रमं प्रयातोऽसौ वासनरे मुकुण्ठितः प्रक्षाल्यते यदा सोऽस्य रेणुज्ञानोष्णवारिणा तदा संसारपान्तस्य याति मोहश्रमशमम् मोहश्रमे शमं याते स्वस्थान्तःकरणपुमान् अनन्यातिशयाबाधं परं निर्वाणमृच्छति निर्वाणमय एवायम् आत्माज्ञानम् अयोमलः दुःखाज्ञानमया धर्माः प्रकृतेस्ते तु नात्मनः जलस्य नाग्नि संसर्गस्थालीसङ्घात्तथापि हि शब्दोद्रेकादि कान्धर्मांस्तत्करोति यथा नृप तथात्मा प्रकृते सङ्गात् अहं मानादि दूषितः भजते प्राकृतान् धर्मान् अन्यस्तेभ्यो हि सोऽव्ययः तदेतत् कथितं बीजम् अविद्याया मया तव क्लेशानां च क्षयकरं योगात् अन्यन्न विद्यते खाण्डिक्य उवाच तं ब्रवीः महाभागयोगं योगविदुत्तम विज्ञातयोगशास्त्रार्थस्त्वमस्यां निमिसन्ततो केशिध्वज उवाच योगस्वरूपं खाण्डिक्य श्रूयतां गदतो मम यत्र स्थितो न च वेते प्राप्य ब्रह्मलयं मुनिः यत्र स्थितो न च्यवते प्राप्य ब्रह्मलयं मुनिः मन एव मनुष्याणां कारणं बन्धमोक्षयोः बन्धाय विषयासङ्गी मुक्त्यै निर्विषयं मनः विषयेभ्य समाहृत्य विज्ञानात्मा मनो मुनिः चिन्तयेन्मुक्तये तेन ब्रह्मभूतं परेश्वरम् आत्मभावं नयत्येनं तद्ब्रह्यध्यायिनं मुनिं विकार्यमात्मनक्षक्त्या लोहमाकर्षको यथा आत्मप्रयत्नसापेक्षा विशिष्टा या मनोगतिः तस्य ब्रह्मणि संयोगो योग इत्यभिधीयते एवमत्यन्तवैशिष्ट्ययुक्तधर्मोपलक्षणः यस्य योगः स वैयोगी मुमुक्षुरभिधीयते योगयुक् प्रथमं योगी युञ्जानो ह्यभिधीयते विनिष्पन्नः समाधिस्तो परं ब्रह्मोपलब्धिमान् यद्यन्तराय दोषेण दोष्यते चास्य मानसं जन्मान्तरैरभ्यसतो मुक्तिपूर्वस्य जायते विनिष्पन्नसमाधिस्तो
मुक्तिं तत्रैव जन्मनि प्राप्नोति योगी योगाग्नि दग्धकर्मच्च योचिरात् ब्रह्मचर्य महिंसां च सत्यास्तेया परिग्रहान् सेवेत योगी निष्कामो योग्यतां स्वमनोनयन् स्वाध्याय शौच संतोष तपांसि नियतात्मवान् कुरुवीत ब्रह्मणि तथा परस्मिन् प्रवणं मनः एते यमा स नियमाः पञ्च पञ्च च कीर्तिताः विशिष्ट फलधा काम्या निष्कामानां विमुक्तिदाः एकं मद्रासनादीनां समस्थाय गुणैर्युतः यमाख्यैर्नियमाख्यैश्च युञ्जीत नियतो यतिः प्राणाख्यमणिलं वश्यम् अभ्यासात् कुरोते तु यत् प्राणायाम सविज्ञेयः सबीजो बीज एव च परस्परेणाभिभवं प्राणापानौ यथा निलो कुरुत सद्विधानेन तृतीय संयमात्तयोः तस्य चालम्बनवतः स्थूलरूपं द्विजोत्तमम् आलम्बनमनन्तस्य योगिनोऽभ्यस्सत स्मृतम् शब्दादेष्वनुरक्ताणि निगृह्याक्षाणि योगवेत् कुर्याच्चित्तानुकारिणि प्रत्याहारपरायणः वश्यता परमातेन जायतेति चलात्मनाम् इन्द्रियाणाम् अवश्यैस्तैर्न योगी योगसाधकः प्राणायामेन पवने प्रत्याहारेण चेन्द्रिये वशीकृते ततः कुर्यात् स्थितं चेत् शुभाश्रये खाण्डिक्य उवाच कथ्यतां मे महाभागा चेतसो य शुभाश्रयः यदाधारम् अशेषं तद्धन्ति दोषमलोद्भवम् केशिध्वज उवाच आश्रयश्चेतसो ब्रह्म द्विधा तच्च स्वभावतः भूपमूर्तम् अमूर्तं च परं चापरमेव च त्रिविधा भावना भूप विश्वमेतन्निबोधतां ब्रह्माख्या कर्मसंज्ञा च तथा चैवोभयात्मिका कर्मभावात्मिका एका ब्रह्मभावात्मिका परा उभयात्मिका तथैवान्या त्रिविधा भावभावना सनन्दनादयो एतो ब्रह्मभावनया युताः कर्मभावनया चान्ये देवाद्यास्थावरावराः हिरण्यगर्भादिषु च ब्रह्मकर्मात्मिका द्विधा बोधाधिकारयुक्तेषु विद्यते भावभावना अक्षिणेषु समस्तेषु विशेषज्ञानकर्मसु विश्वमेतत्परं चान्यद्भेदभिन्नदृशां नृणाम् प्रत्यस्तमेत भेदं यत् सत्तामात्रमगोचरं वचसामात्मसंवेद्यं
ज्ञानं ब्रह्म संजितं तच्च विष्णो परं रूपं अरूपाक्य मनुत्तमं विश्वस्वरूप वैरूप्य लक्षणं परमात्मनः न तद्योग युजा शक्यं नृपचिन्तयितुं यतः ततस्तूलं हरेरूपं चिन्तयेत् विश्वगोचरम् हिरण्यगर्भो भगवान् वासुदेव प्रजापतिः मरुतो वसवो रुद्रा भास्करास्तारकाग्रहाः गंधर्व यक्ष दैत्याद्यः सकला देवयोनयः मनुष्य पशव शैलाः समुद्र सरितो द्रुमाः भूप भूतान्य शेषाणि भूतानां ये च हेतवः प्रधानादि विशेषांतं चेतना चेतनात्मकम् एकपादं द्विपादं च बहुपादं अपादकम् मूर्तम् एतद्धरे रूपं भवनात्रित्तयात्मकम् एतत् सर्वं इदं विश्वं जगत् एतच्चराचरं परब्रह्मस्वरूपस्य विष्णो शक्तिसमन्वितम् विष्णुशक्तिः परा प्रोक्ता क्षित्रज्ञाख्या तथा परा विष्णुशक्ति परा प्रोक्ता क्षित्रज्ञाख्या तथा परा अविद्या कर्म संज्ञाज्ञा तृतीया शक्तिरिष्यते यया क्षित्रज्ञ शक्तिस्सा वेष्टिता नृप सर्वगा संसारतापानखिलान् अवाप्नोत्यति सन्ततान् तया तिरोहि तत्वाच्च शक्तिक्षेत्रज्ञसंजिता सर्वभूतेषु भूपाल तारतं येन लक्ष्यते अप्राणवत् सुस्वल्पासा स्थावरेषु तथोधिका सरीसृपेषु तेभ्योऽपि ह्यतिशक्त्यपतत्रिषु पातत्रिंभ्यो मृगास्तेभ्यस्तच्छक्त्या पशवोऽधिकाः पशुभ्यो मनुजाश्चाते शक्त्या पुंसप्रभाविताः तेभ्योऽपि नागगन्धर्व यक्षाद्या देवता नृप शक्रः समस्तदेवेभ्यस्ततश्चाति प्रजापतिः हिरण्यगर्भोऽपि ततः पुंसशक्त्युपलक्षितः एतान्य शेषरूपाणि तस्य रूपाणि पार्थिव यतस्तच्छक्तियोगेन युक्त तानि नभसा यथा द्वितीयं विष्णु संज्ञस्य योगिध्येयं महामते अमूर्तं ब्रह्मणो रूपं यत्सदित्युच्यते बुधैः अमूर्तं ब्रह्मणो रूपं यत्सदित्युच्यते बुधैः समस्ता शक्ति यश्चैतान् नृप यत्र प्रतिष्ठिताः तद्विश्वरूप वैरूप्यं रूपमन्यद्धरेर्महत् समस्तशक्तिरूपाणि तत्करोति जनेश्वर देवतेर्यं मनुष्यादि चेष्टावन्ति स्वलीलया जगताम् उपकाराय न स कर्म निमित्तजा चेष्टा तस्य प्रमेयस्य व्याप्यन्यव्याहतात्मिका
तद्रूपं विश्वरूपस्य तस्य योग युजानृप चिन्त्यमात्म विशुद्ध्यर्थं सर्वकिल्बिषनाशनम् यथाग्ने रुद्धतशिकः कक्षं दहति सानिलः तथा चित्तस्थितो विष्णोर्योगिनां सर्वकिल्बिषम् तस्मात् समस्तशक्तीनाम् आधारे तत्र चेतसः कुर्वीत संस्थितिं सात्तो विज्ञेया शुद्धधारणा शुभाश्रयस्य चित्तस्य सर्वगस्याचलात्मनः त्रिभावभागनातीतो मुक्तये योगिनो नृप त्रिभावभागनातीतो मुक्तये योगिनो नृप अन्ये तो पुरुषव्याघ्रचेतसो ये व्यपाश्रयाः अशुद्धास्ते समस्तास्तु देवाद्या कर्मयोनयः मूर्तं भगवतो रूपं सर्वापाश्रय निःस्पृहम् एषा वै धारणप्रोक्ता यच्चित्तं तत्र धार्यते यच्च मूर्तं हरेरूपं यादृक्चिन्त्यं नराधिप तच्छ्रूयताम् अनाधारा धारमानोपपद्यते प्रसन्नवदनं चारुपद्मपत्रोपमीक्षणम् सुकपोलं सुविस्तीर्ण ललाटफलकोज्ज्वलम् समकर्णांत विन्यस्त चारुकुंडल भूषणम् कंबुग्रीवं सुविस्तीर्ण श्रीवत्सांकित वक्षसं वलित्रिभंगिना मग्न नाभिना युदरेण च प्रलंबाष्ट भुजं विष्णुं अथवापि चतुर्भुजं समस्तितो रोजंघं च सुस्थिताङ्घ्रीवराम्बुजं चिन्तयेत् ब्रह्मभूतं तं पीतनिर्मलवाससं किरीटहारकेयूरकटकादिविभूषितं शार्ङ्गशङ्खगदाखड्गचक्राक्षवलयान्वितं वरदाभयहस्तं च मुद्रिकारत्नभूषितम् चिन्तयेत् तन्मयो योगी समाधायात्ममानसं तावत् यावत् दृढीभूता तत्रैव नृपधारणा व्रजत्तस्तिष्ठतोण्यद्वा स्वेच्छया कर्म कुर्वतः नापयाति यदा चित्तसिद्धा मन्येत तं तदा ततः शङ्ख गदाचक्र शृङ्गीधिरिहितम्बुदः ततः शङ्ख गदाचक्र शृङ्गीधिरिहितम्बुदः चिन्तयेत् भगवद्रूपं प्रशान्तं साक्षसूत्रकम् सा यदा धारणा तद्वत् अवस्थानवती ततः किरीटकेयूरमुखैर्भूषणैरहितं स्मरेत् तदेकावयवं देवं चेतसा हि पुनर्बुधः कुर्यात्ततो वयविनी प्रणिधानपरो भवेत् तद्रूपप्रत्यया चैका सन्ततिश्चान्य निःस्पृहा तद्ध्यानं प्रथमैरङ्गैः षड्भिर्निष्पाद्यते नृपः
तस्यैव कल्पनाहीनं स्वरूपग्रहणं हियत् मनसा ध्याननिष्पाद्यं समाधिसोभिधीयते। विज्ञानं प्रापकं प्राप्ये परे ब्रह्मणे पार्थिव प्रापणीयस्तथैवात्मा प्रक्षेना शेषभावनः। क्षेत्रज्ञ करणिज्ञानं करणं तस्य तेन तत् निष्पाद्य मुक्तिकार्यं वै कृतकृत्यं निवर्तते। तद्भावभावमापन्नस्ततोऽसौ परमात्मना भवत्यभेदी भेदश्च तस्याज्ञानकृतो भवेत्। विभेदजनके ज्ञाने नाशमात्यन्तिकं गते आत्मनो ब्रह्मणो भेदं असन्तं करिष्यति। इत्युक्तस्ते मया योगः खण्डिक्य परिपृच्छतः संक्षेपविस्तराभ्यां तु किमन्यत् क्रियतां तव। खाण्डिक्य उवाच कथिते योगसद्भावे सर्वमेव कृतं मम तवोपदेशेनाशेषो नष्टश्चित्तमलोयतः। ममेति यन्मया चोक्तम् असद् एतन्न चान्यथा नरेद्रगदितुं शक्यम् अपि विज्ञेयवेदिभिः। अहं ममेत्य विद्येयं व्यवहारस्तथा नयोः परमार्थस्त्वसंलापो गोचरेव च साम्नयः। तद्गच्च श्रेयसे सर्वं ममैतद्भवता कृतं यद्विमुक्तिप्रदो योगः प्रोक्त केषिद्वजाव्ययः। श्रीपराशर उवाच यथार्हं पूजया तेन खाण्डिक्येन स पूजितः आजगाम पुरं ब्रह्मं ततः केषिध्वजो नृपः। खाण्डिक्योऽपि सुतं कृत्वा राजानं योगसिद्धये वनं जगाम गोविन्दे विनिवेशितमानसः। तत्रैकान्तम् अतिर्भूत्वा यमादिगुणसंयुतः विष्माक्ये निर्मले ब्रह्मन् यवापनृपतिर्लयम्। केषिध्वजो विमुक्त्यर्थं स्वकर्मक्षपणोन्मुखः बुभुजे विषयान् कर्म चक्रे चानभिसंहितम्। अकल्याणोपभोगैश्च क्षीणपापो मलस्तथा अवापसिद्धिमत्यन्तां तापक्षय फलां द्विज। अवापसिद्धिमत्यन्तां तापक्षय फलां द्विज। इति श्रीविष्णुपुराणे षष्ठांशे सप्तमोऽध्यायः।